ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। श्रीमद्भागवत महापुराणम् प्रथमस्कन्धः षोडशोऽध्यायः। श्रुत उवाच ततः परीक्षिन् द्विजवर्यशिक्षया महिं महाभागवत सशासः यथा हि श्रुत्यामपि जातकोविदाः समाधिसन् विप्रमहद्गुणस्तथा सौत्तरस्य तनया उपैमे मैरावतीं जनमेजयादिश्चतुरस् तस्यामुत्पादयत् सुतान् आचहार स्वमेधास्त्रे गंगायां भूरि दक्षिणान् शारदवतं गुरुं कृत्वा देवायत्राक्षिगोचराः निजग्राहौ जशा वीरः कलिं दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं घ्नन्तं गोमिथुनं पदा। सौनक उवाच कस्य हेतुर्निजग्राह कलिं दिग्विजये नृपः हृदेव छिन्न दिग्शूद्र कोशौ गाम्यपदाहनद तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयम् अथ भाष्यपदाम्भोज मकरन्दलिहांसतां किमन्येन सदा लापैरायुषो यद् सदव्ययः क्षुद्रायुषां नृणामङ्गं मर्त्यानामृतमिच्छताम् इहोपहूतो भगवान् मृत्योः शामित्रकर्मणि न कश्चिन् म्रियते तावद् यावदास्तैहान्तकः एतदर्थं हि भगवान् नाहूतः परमर्षिभिः अहो नृलोके पीयेत हरिलीलामृतं वचः मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया रीयते नक्तं दिवा च व्यर्थकर्मभिः। श्रुत उवाच यदा परीक्षित् कुरुजाङ्गले शृणोद कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्तां मनति प्रियां ततः सरासनं संयुगसौण्डिराददे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् वृतो रथास्वद्विपपत्तियुगतया स्वसेनया दिग्विजयाय निर्गतः भद्रासुं कीर्तुमालं च भारतं चोत्तरान् कुरुन् किं पुरुषादीनि वर्षाणि विजित्य जगृहे बलम् तत्तत्रोपशिणवानः स्वपूर्वेषां महात्मनां परिगृह्यमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रात अश्वत्थाम्नोऽत्र तेजसः स्नेहं च वृष्णिपार्थानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रत्युज्जृम्भितलोचनः महाधनानिवासांसि ददौ हारान् महामनाम् सारथ्यपार्षदसेवनसख्यदौत्य वीरासनानुगमनस्तवन प्रणामान् स्निग्धेषु पाण्डुषु जगत् प्रणतिं च विष्णोरं भक्तिं करोति नृपतेश्चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमनवहं नातिदूरि किलाश्चर्यं यदास्यत् तन्निबोधमि धर्मपदैकेन चरणभिक्षायामुपलभ्यगां पृच्छति स्मास्तुवदनां विवत्सामिव मातरं। धर्म उवाच कच्चिदभद्रेणामयमात्मनास्ते विच्छायासेम्लायत सन्मुखेन आलक्ष्ये भवति मन्तराधिं दूरे बन्धुं शोचसि कञ्चनाभ पादैः नूनं शोचसि मैघपादमात्मानं वा वृषलैर्भोक्षमाणम् आहो सुरादिनऋतयज्ञभागा प्रजा उतस्मिन् मघवत्यवर्षति अरक्षमाणा स्त्रिय उर्विबालान् शोचस्य तु पुरुषादैरिवातान् वाचं देवीं ब्रह्मकुले कुकर्मण् यब्रह्मण्ये राजकुले कुलाग्रन् किं क्षत्रबन्धुन् कलिनोपशिष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वासनपानवासा स्नानव्यवायुन्मुखजीवलोकम् यद्वाम्बते भूरि भरावतार कृतावतारस्य हरिर्धरित्रे अन्तर्हितस्य स्मरति विशिष्टा कर्माणि निर्वाणविलम्बितानि इदं मम चक्षुतवाधिमूलं वसुन्धरेण विकर्षितासि कालेन वाते बलिनां बलीयसा सुरार्चितं किं ऋतवं वशौभगम्। नरण्योवाच भवान् हि वेद तत् सर्वं यन्मां धर्मान् पृच्छसे चतुर्विर्वर्तसेन पादैर्लोकसुखावहे सत्यं शौचं दया क्षान्तिस्त्यागः सन्तोषार्जवम्
समोदमस्तपः साम्यं तितिक्षोपरति श्रुतम् ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिर्धैर्यं मार्दवमेव च प्रागल्भ्यं प्रश्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिमानो नः कृति एते चान्ये च भगवन्नित्या यत्र महागुणाम् प्रार्थ्यामः त्वमिच्छद्भ्य न विस्यन्ति स्म कर्हिचित्तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतम् शोचामि रहितं लोकं पाप्मनः कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमं देवान् पितॄन् साधुन् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवदप्रपन्ना शास्त्री स्ववासं समरं बिन्दवनं विहाय यत्पादशौभगमलं भजते नुरगताम् तस्याहमब्जकुलिशाङ्कुशकेतुकेते श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी श्रीनत्यरोचौपलभ्य ततो विभूतिं लोकान् समाम्य श्रीजदुत्स्मयतिं ददन्ति यो वै ममाति परमासुरवंशराज्ञामक्षोहिणी सतमपानुतदात्मतन्ध्रात्वान्दु खर्तान्दुस्तमून पदमात्मनि पौरुषेण सम्पादयन् यदुषुरं व्यमविद्प्रदङ्गः कावा सहित विरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजलभैः स्थैर्यं समानमहरण्यं मधुमाङ्गिनीनाम् अरोमोत्सवो मम यदङ्घ्रिविटाङ्कितायां तयोरेवं कथयतु पृथिवीर्धर्मयोस्तदा परिच्छिन्नावराजर्षि प्राप्तः प्राचीं सरस्वतीम् तयोरेवं कथयतु पृथिवीर्धर्मयोस्तदा परिच्छिन्नावराजर्षि प्राप्तः प्राचीं सरस्वती जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथ्वीधर्मसंवादो नाम 16 अध्यायः।